हिरण्यवर्णामृणीं सवर्णरजतश्रदां चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो महावः तां महावभजातवेदो लक्ष्मीमनपकामणीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणः अश्वभूर्वामृतमध्यामस्तिनादप्रबोधिनीं श्रियं देवीं उपक्वये श्रीर्मा देवीषदां कां स्वस्पदां हिरण्यन्द्राहारां ज्वलन्तीं तृप्तां धृपयन्तीं पद्मे स्थितां पद्मवर्णां द्वायोपक्वयेषिं चन्द्रां प्रभासामसुधां ज्वलन्तीं श्रियं लोके धेभुजुड्ढावतारां त्वां पद्मने मेघं शरणमहं प्रपद्ये लक्ष्मीर्नेरस्यधां त्वां वृणे आदित्यवर्णे तपसोदजातो वनस्पति तव वृक्षोदबिल्वः तस्य बलानि तपसा न दन्तमायान्तराजास्य भाग्याः लक्ष्मीम् उपैतुमां देवसः कीर्तिस्य मणिनाशः प्रादुर्बोधोद्विराशेष्मिर्दमध्यं ददाति मे तुभ्यवाचामलां ज्येष्ठां लक्ष्मीनाशयाम्यहम् अबोधिवसमाध्यन्त सर्वान्नदमे ग्रहात् चन्दद्भारान्दुराधरिषा नित्यपुष्टाङ्गरीषिणीम् ईश्वरीगुं सर्वभूतानां त्वाम्योपक्वयेषयं मनसः काममाहूधिं वाचसत्यमशीमः पशूनां रूपमन्यस्य मयि श्रेयतामसः कर्दमेण प्रजाभूतमयिशम्भवकृतमां श्रियं भासय मे कुले मातरं पद्ममालिनीम् आपस्तुतं श्रद्धा निजग्नीतपस मे गृहे निजदेवीं मातरज्ञं श्रियं भासय मे कुले हाद्राभिष्करणे मड्डीं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो महावः तां महावजातवेदो लक्ष्मीमनपकामनीं यस्यां हिरण्यं प्रभूतं गावो धास्पदे विन्देयं पुरुषाणः पद्मप्रिये पद्मनपद्मास्ते पद्मालये पद्मसभायदाक्षीं विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्ममहितन्निधस्यां श्रिये जातश्रियः निर्याय सृजं वयोधनद्रव्यो धातो श्रियं वशानामृतोत्तमायं भवन्ति सत्यां समितामृतद्योणे श्रिये वैनन्दश्रियामादधाते चन्द्रसमृतावषट्युद्धं सन्दद्धं सञ्जीयत प्रजया वसुभिः एवं भेदा ॐ देवी च विद्महे विष्णुपत्नी च धीमः तन्नो लक्ष्मीं प्रचोदयात् ॐ देवी च विद्महे विष्णुपत्नी च धीमः तन्नो लक्ष्मीं प्रचोदयात् पर्याभ्यानन्दरायाय सर्वस्तोमोदराद्रुतमहद्भवते सर्वस्याब्धः सर्वस्य जद्धः सर्वमेव धेनोऽप्नोति सर्वं जयति वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नारसिंहं भीषणं बद्धं मृत्युं नमाम्यहम्।